हरिः ओम् नमस्सर्वेभ्यः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः द्वितीयः इत्यस्य अद्य 14 पाठः। पूर्वस्मिन् पाठे समासप्रकरणस्य अध्ययनं समाप्तम्। अद्य अग्रे सरामः। तद्धितप्रकरणं one of my favorites, also comparatively simple as against the samasa prakaranam. बहुनि सूत्राणि सन्ति, बहवः नूतनाः शब्दाः अस्माभिः पठिष्यन्ते, परन्तु विशेषरूपेण व्याख्यानं किमपि नास्ति। प्रारभामहे। तत्र तद्धितप्रकरणस्य प्रारम्भे आदौ केचन विषयाः पीठिकारूपेण अस्माभिः द्रष्टव्याः। सर्वैः प्रायेण एते विषयाः ज्ञायन्ते, किञ्चित् पुनरावर्तनरूपेण एव पश्यामः। किं नाम तद्धितप्रत्ययाः? तद्धितः इति शब्दः तेभ्यः हितः तद्धितः अनेन प्रकारेण सिद्ध्यति। तेभ्यः इत्युक्ते प्रयोगेभ्यः। प्रयोगे अस्माकं वाक्येषु नूतनाः शब्दाः, नूतनानि प्रातिपदिकानि येषां साहाय्येन, येषां योजनेन सिद्ध्यन्ति, ते सर्वे तद्धितप्रत्ययाः इति सामान्यः आशयः। एते सर्वे प्रत्ययाः प्रातिपदिकेभ्यः विधीयन्ते। वस्तुतस्तु एते सर्वे सुबन्तेभ्यः विधीयन्ते, परन्तु प्रक्रियायां सुप् प्रत्ययस्य लोपः भवति, अतः प्रातिपदिकेभ्यः विधीयन्ते इति वक्तुं शक्यम्। अतः एते सर्वे प्रत्ययाः प्रातिपदिकेभ्यः विधीयन्ते। एकस्मात् प्रातिपदिकात् एतेषां योजनं कृत्वा भिन्नेषु अर्थेषु नूतनप्रातिपदिकानाम् अत्र निर्माणं भवति। यथा दशरथ इति प्रातिपदिकमस्ति, तत्र अपत्यम् इति अर्थः संस्थाप्यते। दशरथ इति शब्दात् प्रारम्भं कृत्वा दशरथस्य अपत्यम् इत्यस्मिन् अर्थे नूतनः शब्दः कथं भवति इति प्रश्ने कृते दशरथ इति शब्दात् तत्र इय इति तद्धितप्रत्यये कृते दाशरथिः इति शब्दः सिद्ध्यति। अनेनैव प्रकारेण भिन्नाः अर्थाः सन्ति। इन्द्रः इति शब्दः अस्ति, तत्र इन्द्रस्य भक्तः इति नूतनः अर्थः अस्माभिः वक्तव्यः चेत् तत्र इन्द्र इत्यस्मात् शब्दात् अण इति प्रत्ययः भवति। व्याकरणम् इति शब्दः अस्ति, व्याकरणस्य अध्ययनं करोति इति वक्तुम् इच्छामश्चेत् व्याकरणशब्दात् अपि अण प्रत्ययः भवति। जनानां समूहः, जन इत्यस्मात् समूहार्थे तल इति प्रत्ययः भवति। शक्तिः अस्मिन् अस्ति, अत्र अस्मिन् अस्ति, अस्य अस्ति, एतयोः अर्थयोः शक्ति इति शब्दात् मतुप् इति प्रत्ययः भवति। अनेन प्रकारेण अष्टाध्याय्यां पाणिनिना आहत्य 140+ भिन्नाः अर्थाः उक्ताः सन्ति। अत्र केवलं केचन अर्थाः एव अस्माभिः दृष्टाः। अपत्यम् इति अस्ति, देवता इति अस्ति, अधीते अस्ति, समूहः अस्ति। अनेन प्रकारेण 140+ अर्थाः तत्र सन्ति। एतेषु सर्वेषु अर्थेषु मिलित्वा आहत्य 280+ प्रत्ययाः अपि तत्र पाठिताः सन्ति। Obviously this is easy said than done. सर्वे प्रत्ययाः सर्वेभ्यः प्रातिपदिकेभ्यः सर्वेषु अर्थेषु न विधीयन्ते. So there is a complex relationship of sutras and utsarga, apavada and so on. So यथा केवलम् अपत्यम् इत्येव स्वीकुर्मश्चेत् दशरथ इत्यस्मात् इय प्रत्ययः भवति, परन्तु विनतायाः अपत्यं तत्र ढक प्रत्ययः भवति। शिवस्य अपत्यं तत्र अण प्रत्ययः भवति। षटकायाः अपत्यं तत्र ऐरक प्रत्ययः भवति। अनेन प्रकारेण केवलम् अपत्यार्थे एव बहवः प्रत्ययाः तत्र उक्ताः सन्ति। अतः आहत्य 140+ अर्थाः, giving a total of 280+ प्रत्ययाः, there is a complex relationship that is going on. एतस्यैव निर्देशार्थम् अष्टाध्याय्यां 1000+ सहस्राधिकानि सूत्राणि अपि सन्ति. So Ashtadhyayi has a total of 4000 sutras. A quarter of them, more than 25%, is purely on the Tadhita section.
So even if you master the tadhitas completely without doing anything else, still you will master more than 25% of Ashtadhyayi. एतत् सर्वं पीठिकारूपेण अलम्. इदानीम् अस्माकं पुस्तके विद्यमानानां लेखानाम् अध्ययनं प्रारभामहे. अद्यतनपाठ्ये एव आहत्य 15 प्रत्ययानां लघुरूपेण अध्ययनं कुर्मः. तत्र विशेषरूपेण व्याख्यानस्य अध्ययनं नापेक्षते. केवलं किं सूत्रं, कः प्रत्ययः, किम् उदाहरणम् इत्येव अस्माभिः स्मरणे स्थापनीयम्. प्रारभामहे. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 97-शततमः पाठः च्वी प्रत्ययः तथा साति प्रत्ययः इत्येतयोः प्रत्यययोः विषये किञ्चित् प्रतिपादयति. तत्र च्वी प्रत्ययः सर्वपरिचितः एव. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके अपि च्वी प्रत्ययः आसीत्. तत्र अभूत तद्भावस्य निर्देशार्थं च्वी प्रत्ययः भवति. अभूत तद्भावः इत्युक्ते किम्? कस्मिंश्चित् पदार्थे कश्चन गुणः, कश्चन विकारः पूर्वं नासीत् परन्तु इदानीम् आगतः. यथा कश्चन कुम्भकारः अस्ति, तेन घटः निर्मितः. इदानीं घटस्य वर्णः मृत्तिकायाः वर्णः एव, परन्तु अनेन कुम्भकारेण इदानीं शुक्लवर्णं स्वीकृत्य तस्य आरोपणं घटे कृतम्. He painted the pot with the white color. अतः पूर्वं तस्मिन् घटे शुक्लत्वं नासीत्, इदानीं तस्मिन् घटे शुक्लत्वम् आगतम्. अतः अभूत तद्भावः. अभूत पूर्वं नासीत्, इदानीम् आगतम्. अभूत तद्भावः इत्यस्य निर्देशार्थं पूर्वम् अविद्यमानः विकारः, विकारः इत्युक्ते ट्रान्स्फॉर्मेशन, तस्य पदार्थे इदानीम् आरोपणम् अभवत् इत्यस्मिन् अर्थे च्वी इति प्रत्ययः तत्र विधीयते. उदाहरणं किं? मृत्तिकया निर्मिते घटे चित्रणेन शुक्लत्वस्य आरोपणं कृतम्. So he colored the pot with the white color. घटे पूर्वं शुक्लत्वं नासीत्, इदानीं शुक्लत्वं जातम् इति अर्थः. एतादृशः यः अभूत तद्भावः अस्ति तस्यैव निर्देशार्थं संपद्यते इति विशिष्टं तिङन्तं भाषायां प्रयुज्यते. अतः अशुक्लः शुक्लः संपद्यते इति वदामः. अशुक्लः शुक्लः भवति इति वदामश्चेत् दोषः नास्ति, बट देयर इज अ टिपिकल स्टाइल ऑफ स्पीकिंग. अशुक्लः शुक्लः संपद्यते इति वाक्यप्रयोगः क्रियते. एतादृशः अशुक्लः शुक्लः संपद्यते इति वाक्यप्रयोगः यदा क्रियते तदा तत्र निर्दिष्टस्य अभूत तद्भावस्य दर्शनार्थं निर्देशार्थं च्वी इति कश्चन प्रत्ययः तत्र विकारवाचि शब्दाद् भवति. इत्युक्ते शुक्ल इति शब्दः अस्ति, पूर्वं शुक्लत्वं नासीत्, इदानीं शुक्लत्वं प्राप्तम्, अतः शुक्ल इति विकारवाचकः शब्दः. तस्मात् च्वी इति प्रत्ययः भवति. कदा भवति इति चेत् केवलं, एंड दिस इज वेरी इंपॉर्टेंट, केवलं क्रू भू तथा अस इत्येतेषां धातूनां योगे एव विकारवाची शब्दात् अभूत तद्भावे क्रूभू अस्ति योगे, सूत्रे अपि अस्ति, अभूत तद्भावे क्रूभू अस्ति योगे संपद्यकर्तरी च्विः इति सूत्रेण च्वी इति प्रत्ययः भवति. प्रक्रियायां च्वी इति प्रत्ययस्य संपूर्णरूपेण लोपः भवति. अतः केवलं शुक्ल इति अवशिष्यते, परन्तु तत्र शुक्ल इत्यस्य अन्तिम अकारस्य ईकारादेशः भवति. सो वी से शुक्ल प्लस च्वी, शुक्ल प्लस नथिंग, लोपः भवति शुक्ली. तत्र दीर्घ इकारादेशः, देयर इज अ टाइपिंग मिस्टेक ऑन द स्लाइड, दीर्घ इकारादेशः भवति, शुक्ली इति शब्दः सिद्ध्यति. अयं शब्दः नित्यं क्रू भू तथा अस् इत्येतेषाम् उपस्थितौ एव प्रयोक्तव्यः. अतः घटः शुक्ली भवति इति वदामः. घटः शुक्ली भवति, तत्र विद्यमानः च्वी प्रत्ययः एव पूर्वं घटः अशुक्लः आसीत्, इदानीं घटः शुक्लत्वं प्राप्तवान् इति सर्वं स्पष्टीकरोति.
अतः शुक्ली भवति इत्यत्र विद्यमानेन च्वी प्रत्ययेनैव अभूत तद्भावस्य निर्देशः भवति। अनेनैव प्रकारेण कृ धातोः योगे देवदत्तः घटं शुक्लीकरोति, अस धातोः योगे घटः शुक्ली स्यात्। तत्र लकारस्य बन्धनं नास्ति, कोऽपि लकारः भवितुमर्हति। तत्र लकारप्रत्ययः भवेत् इति अपि न आवश्यकं, कृदन्तम् अपि भवितुमर्हति। स्पष्टीकृत्य, तत्र स्पष्ट इत्यस्य च्वी प्रत्यये कृते स्पष्टी इति भवति, अभूत तद्भावः। पूर्वम् अस्पष्टम् आसीत्, इदानीं स्पष्टं जातं। दूरीभवति, उष्णीभूतम् इति बहवः प्रयोगाः। अत्र किं ज्ञातव्यम्? केवलं कृ भू तथा अस् इत्येतेषां योगे एव अस्य प्रत्ययस्य प्रयोगः भवति। अतः स्पष्टी वर्तते, स्पष्टी भासते, शुक्ली पश्यति इत्येते प्रयोगाः साधुत्वं न प्राप्नुवन्ति। एते सर्वे असाधु प्रयोगाः एव। च्वी प्रत्ययान्त शब्दाः अव्ययसंज्ञकाः सन्ति। अतः शुक्ली इति अव्ययमस्ति, तथैव तस्य प्रयोगः करणीयः। शुक्लीं करोति इति न वक्तव्यं, शुक्ली करोति, शुक्ली भवति, शुक्लीकृत्य, शुक्लीभूय इत्येतम् एव वक्तव्यम्। च्वी प्रत्ययान्त शब्दाः पदसंज्ञकाः अपि सन्ति, अव्ययानामेव पदसंज्ञा भवति। अतः अत्र शुक्ली करोति इति पदद्वयम्, and therefore I always write it with a space. It's not necessary, but it reminds me that it's a padadvayam. परन्तु कृदन्तस्य प्रयोगः यदा क्रियते तदा तत्र गतिसमासः भवति। अतः शुक्लीकृत्य इत्यत्र एकमेव पदम्, अतः स्पष्टीकृत्य इति एकमेव पदम्, उष्णीभूत इति एकमेव पदम्, परन्तु दूरीभवति इत्यत्र पदद्वयं विद्यते इति अत्र आशयः। इदानीम् अस्यैव च्वी प्रत्ययस्य सन्दर्भे साति इति कश्चन अन्यः प्रत्ययः अपि कुत्रचित् विकल्पेन भवति। तस्मिन् विषये इदानीं पश्यामः। अयम् अभूत तद्भावः यः अस्माभिः इदानीं दृष्टः, तस्य सामान्यरूपेण प्रकारद्वयं क्रियते। प्रकारद्वयं किमिति चेत् कार्त्स्न्येन अभूत तद्भावः तथा च व्याप्त्या नो चेत् अभिविद्या अभूत तद्भावः। वदामि, स्पष्टीकरोमि। कार्त्स्न्येन अभूत तद्भावः, एकः घटः आसीत्, सम्पूर्णरूपेण तस्य शुक्लवर्णः प्राप्तः। So the pot was completely transformed into white. This particular transformation is called कार्त्स्न्येन अभूत तद्भावस्य प्राप्तिः. The original entity did not have that property, and the entire entity got the property without a small part being left behind. It's not the half pot that is colored. Sampurnaha ghataha tatra शुक्लीभूतः इति आशयः। अतः यत्र पदार्थे अभूत तद्भावस्य सम्पूर्णरूपेण इत्युक्ते कार्त्स्न्येन आरोपणं भवति, सम्पूर्णः घटः शुक्लतां प्राप्नोति, तत्र अभूत तद्भावस्य निर्देशार्थं विभाषा सातिकार्त्स्न्ये इति सूत्रं। वस्तुतः अष्टाध्याय्याम् एतानि सर्वाणि अपि सूत्राणि क्रमेणैव सन्ति। अत्र 5450 अभूत तद्भावे क्रूभू अस्ति योगे सम्पद्य कर्तरि च्वी, 5452 विभाषा सातिकार्त्स्न्ये, 5453 अभिविधौ सम्पदा च, 5454 तदधीन वचने, 5455 देयेत्रा च इति सर्वाणि सूत्राणि अत्र अस्माभिः द्रष्टव्यानि। अत्र अभूत तद्भावस्य सम्पूर्णरूपेण कार्त्स्न्येन आरोपणं भवति चेत् विभाषा सातिकार्त्स्न्ये इति सूत्रेण साति इति प्रत्ययः अपि विकल्पेन भवति। किं नाम कार्त्स्न्यं? तत्र किञ्चित् प्रौढभाषाम् उपयुज्य अर्थः दीयते। एकस्याः व्यक्तेः, a single pot, सर्व अवयव अवच्छेदेन, all the aspects, left, right, top, bottom, neck, inside, outside, everything, सर्व अवयव अवच्छेदेन अन्यथा भावः। अन्यथा पूर्वं तत्र शुक्लवर्णः नासीत्, तस्य अन्यथा ऑपोजिट अभवत्। इदानीं तत्र सर्वत्र सर्वेषु अवयवेषु शुक्लवर्णः जातः। सो एकस्याः व्यक्तेः सर्व अवयव अवच्छेदेन अन्यथा भावः इति कार्त्स्न्यम्।
अस्य कार्त्स्न्यस्य निर्देशार्थं साति इति प्रत्ययः भवति। इदानीं ज्ञायतां च्वी प्रत्ययः तु अस्ति एव। च्वी प्रत्यय इज बेसिकली अ सिंपल ट्रांसफॉर्मेशन। तत्र संपूर्णरूपेण अस्ति वा अंशरूपेण अस्ति इति चिन्तनं न क्रियते, परन्तु यदि तादृशं ट्रांसफॉर्मेशन तादृशः विकारः संपूर्णरूपेण अपि अस्ति तर्हि च्वी प्रत्ययस्य विकल्पेन साति इति प्रत्ययः विधीयते। साति इत्यत्र इकारः उच्चारणार्थः, तस्य लोपे कृते सात् इति भवति। युष्माकं पुस्तके दत्तम् उदाहरणं गृहं भस्मसात् अभवत्। लौकिकभाषायां प्रान्तीयभाषायाम् अपि एतादृशाः शब्दाः प्रयुक्ताः दृश्यन्ते। गृहं भस्मसात् अभवत्। पूर्वं गृहं भस्मरूपं नासीत्, परन्तु इदानीं गृहस्य दाहः जातः, सम्पूर्णं गृहम् अशेषेण, not even small part was remaining, सम्पूर्णं गृहं भस्मत्वं प्राप्तम्। अत्र भस्म इति शब्दात् साति इति प्रत्यये कृते भस्मसात् इति शब्दः भवति। विकल्पेन च्वी प्रत्ययः अपि अवश्यं भवति, अतः भस्मीभूतं भस्मीकृतम् इति प्रयोगाः अपि अवश्यं सिद्ध्यन्ति। एवमेव अग्निसात् गृहं, वस्त्रं शुक्लसात्, the entire cloth was whitewashed. लवणं उदकसात्, the entire say salt was drenched in water or mixed in water or become moist, become wet. Drishyam akshisat karoti, the drishya is completely taken by the eyes. Agnis akshisat karoti आदयः प्रयोगाः। साति प्रत्ययान्त शब्दाः अपि अव्ययसंज्ञकाः एव सन्ति, अतः मरुत् शब्दवत् सात् इत्यस्य रूपाणि न वक्तव्यानि। अत्र भस्मसात् नो चेत् उदकसात् एतानि पंचमी एकवचनस्य रूपाणि न सन्ति, लाइक रामात् एंड वृक्षात्। अग्निसात् शुक्लसात् इति साति प्रत्ययः अस्ति इति अपि अत्र स्मर्तव्यम्। अन्यः अपि कश्चन विषयः स्मर्तव्यः। च्वी प्रत्ययस्य विषये अस्माभिः ईकारादेशः उक्तः आसीत्, सः साति प्रत्ययस्य विषये न भवति, अतः भस्मीभूतम् इति वक्तुं शक्यते, परन्तु साति प्रत्ययः अस्ति चेत् भस्मसात् इत्येव वक्तव्यं, भस्मीसात् इति तत्र न वक्तव्यम्। अनेन प्रकारेण अत्र च्वी प्रत्ययः तु सम्पूर्णरूपेण परिवर्तनम् अंशरूपेण परिवर्तनं किमपि अस्ति चेत् च्वी प्रत्ययः भवितुमर्हति। साति प्रत्ययः तु सम्पूर्णरूपेण परिवर्तनम् अस्ति चेत् एव भवितुमर्हति। उभयत्र कृ भू अस इत्येते एव धातवः, अन्ये धातवः एतयोः प्रत्ययोः सन्दर्भे नैव प्रयोक्तव्याः। अग्रे अपि किञ्चित् अस्ति, बहवः विषयाः अग्रे सन्ति वस्तुतः। तत्र पूर्वं मया उक्तम् अभूत तद्भावस्य तत्र द्वौ भेदौ अस्माभिः कृतौ। कार्त्स्न्येन अभूत तद्भावस्य आरोपणम् इति एकं। द्वितीयः भेदः कः? अंशमात्रेण, अंशमात्रेण तत्र अभूत तद्भावस्य आरोपणम्। यत्र बहूनां पदार्थानां कस्मिंश्चित् अंशे, so maybe there was a huge array of huge group of pots and somebody just did a quick spray painting so that each pot got some amount of white color, but not the full pot was not white. So bahunam padarthanam kasminश्चित् अंशे अभूत तद्भावस्य आरोपणं भवति इत्युक्ते तेषु पदार्थेषु अभूत तद्भावस्य व्याप्तिः अस्ति। व्याप्ति, presence of that property, अभिविधिः इति अपि शब्दः प्रयुज्यते, परन्तु साकल्येन आरोपणं नास्ति। No pot has been completely covered with the white, but because a mass painting was done, some part of each pot is randomly being colored as white. So अस्मिन् स्थले यत्र अभूत तद्भावस्य आरोपणं कस्मिंश्चित् अंशे क्रियते, अस्मिन् स्थले अपि साति इति प्रत्ययः अवश्यं भवति, परन्तु तत्र कश्चन भेदः अस्ति, अतः पृथक् रूपेण तस्य विषये सूत्रे उच्यते। तत्र सूत्रं किम्? अभिविधौ संपदा च, अग्रिममेव सूत्रं, विभाषा साति कार्त्स्न्ये तस्मादनन्तरम् अभिविधौ संपदा च। अभिविधौ संपदा च इति सूत्रेण साति प्रत्ययः भवति। कदा भवति? कृ धातुः, भू धातुः, अस धातुः
तथा च सम उपसर्गपूर्वकः पदधातुः एतेषां योगे साति इति प्रत्ययः भवति। पूर्वं यत्र कार्त्स्न्ये चिन्तनं कृतं तत्र सम उपसर्गपूर्वकः पदधातुनासीत्। केवलं क्रू भू अस इत्येतेषां विषये एव तत्र साति प्रत्ययः। अत्र तु क्रू भू अस इत्येतैः सह सम उपसर्गपूर्वकात् पदधातोः अपि विकल्पेन साति प्रत्ययः भवति। तत्र अभिविधिः नो चेत् व्याप्तिः इत्यस्य कौमुद्यां व्याख्या दीयते बहूनां व्यक्तीनां किञ्चित् अवयवाच्छेदेन अन्यथात्वम्. So many objects, small part of each object has been converted or has been transformed. काशिकायामपि तादृशं व्याख्यानमस्ति. अथ अभिविधेः कार्त्स्न्यस्य च कः विशेषः? What is the difference between अभिविधि on one side and कार्त्स्न्य on the other side? अत्र पश्यामः एकदेशेन अपि, एकदेश means one part, एकदेशेन सर्वाः प्रकृतिः विकारम् आपद्यते. All the pots are colored for one part. सः अभिविधिः. किम् उदाहरणं दत्तं? वर्षासु सर्वं लवणम् उदकसात् सम्पद्यते. When the moisture in the air increases, almost all the salt occurring in the city or wherever in that particular area will become moist. It does not necessarily mean that every salt particle is going to be moist. Most of the salt will be moist. So वर्षासु सर्वं लवणम् उदकसात् सम्पद्यते इत्यत्र यत् यत् किमपि लवणम् अस्ति तस्य प्रत्येकम् अंशः तत्र तादृशः जातः इति आशयः. कार्त्स्न्यम् इत्युक्ते किं? तत्र तु सर्वात्मना द्रव्यस्य सम्पूर्णमेव लवणम् इट गॉट डिसॉल्व्ड तादृशः अर्थः तत्र कार्त्स्न्यम् इति शब्दः प्रयुज्यते. तर्हि अत्र साति प्रत्ययस्य किम् उदाहरणम् इति चेत् तदेव उदाहरणं. गृहं भस्मसात् अभवत् इत्येव वाक्यं प्रयोक्तुं शक्यते. तत्र गृहस्य अंशः भस्मीभूतः जातः इति आशयः. So maybe there was a colony, a big fire caught up and small houses, or there was a fire in the building and each individual house got burned to a small extent. So गृहं भस्मसात् अभवत् इत्येव प्रयोगः. तत्र सन्दर्भं दृष्ट्वा निर्णयः करणीयः. कार्त्स्न्ये अस्ति उत अभिविधौ अस्ति, व्याप्तौ अस्ति इति तादृशः निर्णयः करणीयः. अतः गृहं भस्मसात् अभवत् इत्यत्र अग्निना गृहस्य कश्चन अंशः भस्मीकृतः इति आशयः. पक्षे च्वी प्रत्ययः अपि अवश्यं भवति. भस्मीभूतं, भस्मीकृतम् इति उदाहरणानि विद्यन्ते. अत्र कः विशेषः मया पूर्वम् उक्तः इति चेत् सम उपसर्गपूर्वकं पद इति धातोः अत्र प्रयोगः अवश्यं भवति. गृहं भस्मसात् सम्पद्यते इति वदामः. लवणं जलसात् सम्पद्यते. अतः जलसात् नो चेत् भस्मसात् इत्यस्य योगे क्रू भू अस इत्येतैः सह इदानीं सम उपसर्गपूर्वकः पदधातुः अपि भवितुम् अर्हति सात् इति प्रत्ययस्य उपस्थितौ. अन्य धातूनां विषये एतादृशं न करणीयं. केवलम् एते चत्वारः एव धातवः. अतः शुक्लसात् मन्यते, शुक्लसात् पश्यति एतादयः सर्वे असाधु प्रयोगाः. अग्रे अपि इदानीम् अस्माभिः किं दृष्टम्? अभिविधौ सम्पदा च इति दृष्टम्. अग्रे अपि सूत्रद्वयं वर्तते, सरलमेव अस्ति. एतयोः द्वयोः सूत्रयोः अपि भिन्ने अर्थे, भिन्ने सन्दर्भे साति इति प्रत्ययः दीयते. सूत्रद्वयं सरलमेव. इदानीम् अभूत तद्भावस्य सम्बन्धः नास्ति. साति प्रत्ययः भिन्ने अर्थे पाठ्यते. तदधीनः इति अर्थः. तदधीन इत्युक्ते in the custody of or dependent on इति अर्थः. belonging to इति अर्थः. तदधीन इत्यस्मिन् सन्दर्भे इत्यस्मिन् अर्थे क्रू भू अस तथा च समपद एतेषां योगे साति इति प्रत्ययः प्रातिपदिकात् भवति. Understand this point. The pratyaya is not being attached to the dhatu. प्रत्ययस्य योजनं धातोः न क्रियते. प्रत्ययस्य योजनं तु प्रातिपदिकात् एव क्रियते, परन्तु तत्र धातोः योगे सः प्रत्ययः प्रयुज्यते. अतः
तदधीनः in the custody of इत्यस्मिन् अर्थे एतेषां सर्वेषां योगे प्रातिपदिकात् साति इति प्रत्ययः भवति। तदधीनवचने इति सूत्रं। सरलानि उदाहरणानि। मित्राधीनः, मित्रसात् करोति, gives in the custody of a friend or is dependent on the friend. मित्रसात् भवति, मित्रसात् स्यात्, मित्रसात् सम्पद्यते, चत्वारः अपि धातवः भवितुम् अर्हन्ति। राजसात् करोति, राजसात् भूतः, राजसात् सम्पद्यमानः इति भिन्नानि अन्यानि उदाहरणानि। तदनन्तरं विद्यमानं सूत्रं देयेत्राच इति, द लास्ट वन इन द लिस्ट। देयेत्राच तदधीनवचन इति दृष्टं। देयेत्राच इति सूत्रं। तादृशः एव अर्थः तदधीनं देयम्। So to put in the custody as per the rule or as per the agreement. So पूर्वं तदधीन इत्यत्र केवलं custody, in the custody, नो चेत् dependent इति अर्थः आसीत्। इदानीं तस्य अधीनं देयम् इत्यत्र you are going to give in the custody based on certain rules or based on certain mutual agreement. So तस्य अधीनं देयम् इत्यस्मिन् अर्थे एतेभ्यः एव चतुर्भ्यः धातुभ्यः देये त्राच इति सूत्रेण त्रा प्रत्ययः भवति, विकल्पेन साति प्रत्ययः भवति। अत्र च्वी प्रत्ययस्य चिन्तनं मास्तु, केवलं साति प्रत्ययः एव। तत्र पूर्वस्मिन् सन्दर्भे तदधीनः इत्यत्र केवलं साति प्रत्ययः, द्वितीय सन्दर्भे तु त्रा प्रत्ययः अपि अस्ति, साति प्रत्ययः अपि अस्ति। सरलानि एव उदाहरणानि। दक्षिणां ब्राह्मणसात् करोति। सो ब्राह्मणेन पूजा कृता, तत्र नियमम् अनुसृत्य तस्मै दक्षिणा दातव्या, अतः दक्षिणां ब्राह्मणसात् करोति, नो चेत् दक्षिणां ब्राह्मणत्रा करोति इति तत्र रूपं भवति। नियमम् अनुसृत्य ब्राह्मणाय दक्षिणां ददाति इति आशयः। एवमेव माण्डलिकः, सबऑर्डिनेट किंग, सुवर्णं राजसात् करोति। Whatever is the main king, he offers the gold as per the agreement. सुवर्णं राजसात् करोति, राजत्रा करोति, टाइपिंग मिस्टेक। सुवर्णं राजत्रा करोति, राजसात् करोति, नियमम् अनुसृत्य राज्ञे सुवर्णं ददाति इति आशयः। अत्र मया पूर्वमपि उक्तम्, एतयोः अर्थयोः केवलं साति इत्येव प्रत्ययः भवति, च्वी प्रत्ययः न भवति। च्वी प्रत्ययः तु केवलम् अभूत तद्भावे पाठितः अस्ति। अनेन प्रकारेण अस्मिन् पाठे च्वी प्रत्ययः तथा च साति प्रत्ययः बहुषु अर्थेषु पाठितः वर्तते। आदौ तु अभूत तद्भावे च्वी प्रत्ययः, तदनन्तरम् अभूत तद्भावस्य द्वौ भेदौ, तत्र कार्त्स्न्यम् इत्यत्र साति प्रत्ययः, अभिविधिः इत्यत्रापि साति प्रत्ययः, परन्तु तत्र समपद इति अधिकः धातुः। तदनन्तरं च साति इति प्रत्ययः तदधीनः इत्यस्मिन् अर्थे, अन्ते साति प्रत्ययः तथा च त्रा इति प्रत्ययः तदधीनं देयम् इत्यस्मिन् अर्थे प्रयुज्यते। एतत् सर्वं विवरणम् अस्मिन् पाठे दत्तमस्ति। अत्रैव भवतां पुस्तके विद्यमानस्य 97-तमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 87-तमः पाठः। अस्मिन् पाठे दृढ इति शब्दात् के भिन्नाः तद्धितप्रत्ययाः भवितुम् अर्हन्ति तेषां सङ्कलनं कृतम् अस्ति। वस्तुतः तु दृढशब्दात् बहवः प्रत्ययाः भवितुम् अर्हन्ति, परन्तु मुख्यानां 10 प्रत्ययानाम् अत्र सङ्कलनं क्रियते अस्मिन् पाठे। पश्यामः, केचन सूत्रविषयाः, शास्त्रविषयाः अपि अत्र सन्ति। तत्र दृढ इति शब्दः मूलरूपेण द्रुह इति धातोः क्त प्रत्यये कृते सिद्ध्यति। द्रुह प्लस क्त इज दृढ। कठिनं, फर्म इति अर्थः। अस्मात् शब्दात् सिद्धाः केचन तद्धितान्त शब्दाः, तत्र तद्धित प्रत्ययस्य योजनं कृत्वा ये शब्दाः सिद्ध्यन्ति तेषाम् अत्र परिगणनं कृतं वर्तते।
तत्र सर्वप्रथमं तु यदस्माभिः ज्ञातं तेन प्रारभामहे। दृढीकरोति, तत्र दृढ इति शब्दः अस्ति, तत्र अदृढं दृढं करोति इत्यस्मिन् अर्थे क्ष्वी प्रत्यये कृते दृढी इति शब्दः भवति। तत्र प्रक्रियायाम् अस्य च्वौ इति इकारादेशः भवति। दृढीकरोति इति पदद्वयम् इति सर्वमपि अस्माभिः पूर्वं दृष्टम्। अतः देवदत्तः दृढीकरोति, विषयः दृढी भवति, दृढी स्यात्, दृढीकृतं, दृढीभूतम् इत्येते सर्वे प्रयोगाः। अतः अत्र परिगणितः प्रथमः तद्धितान्तशब्दः कः? दृढी इति। तत्र दृढ इति शब्दात् क्ष्वी प्रत्ययः कृतः दृश्यते। तदनन्तरं युष्माकं पुस्तके परिगणितौ द्वौ शब्दौ दृढत्वं, दृढता। सरलौ शब्दौ सर्वैः ज्ञायन्ते एव। तत्र दृढस्य भावः, यथा मधुरस्य भावः मधुरत्वं, मधुरता, लवणस्य भावः लवणत्वं, लवणता, तथैव दृढस्य भावः दृढत्वं नो चेत् दृढता। तत्र तस्य भावस्त्वतलौ इति सूत्रेण त्व प्रत्ययः भवति, तल् प्रत्ययः भवति। दृढत्वं तथा दृढता इति शब्दद्वयम् अत्र सिद्ध्यति। अस्मिन्नेव अर्थे इत्युक्ते भावार्थे दार्ढ्यम् इति शय प्रत्यान्त शब्दः अपि प्रयुज्यते। यथा मधुरम् इत्यस्य माधुर्यम् इति भवति, अनुकूलम् इत्यस्य आनुकूल्यम् इति भवति, तथैव दृढस्य भावः अस्मिन् अर्थे वर्णदृढादिभ्यः शय च इति सूत्रेण दृढ इति शब्दात् शय इति प्रत्यये कृते दार्ढ्यम् इति शब्दः सिद्ध्यति। दृढस्य भावः इत्येव अर्थः। दृढस्य भावः दार्ढ्यम्, अतः दृढता, दृढत्वं, दार्ढ्यम् इति त्रयः अपि शब्दाः समानार्थकः। किञ्च तत्र अस्मिन् सूत्रे वर्णदृढादिभ्यः शञ्च इति रूपेण चकारेण पूर्वस्मात् सूत्रात् इमनिच् इत्यस्यापि अनुवृत्तिः भवति। अतः दृढस्य भावः, the act or the action of being firm or being fixed, दृढस्य भावः इत्यस्मिन् अर्थे इमनिच् प्रत्यये कृते द्रढिमा इति अपि शब्दः सिद्ध्यति। तत्र द्रढिमा इत्यस्मिन् सूत्रे इमनिच् इति प्रत्ययः, अयम् इमनिच् प्रत्ययः पृथ्व्यादिभ्यः इमनिच् वा इत्यस्मिन् सूत्रे पाठितः अस्ति, परन्तु दृढ इति शब्दस्य विषये तु तस्मात् अग्रे विद्यमानं सूत्रं 122 123 अग्रे विद्यमानं सूत्रम् अनेन सूत्रेण तस्य अनुवृत्तिरूपेण ग्रहणं क्रियते। अतः शय इत्यनेन सह इमनिच् इति प्रत्ययः अपि अत्र सिद्ध्यति। अतः दृढ प्लस इमनिच् द्रढिमा इति सिद्ध्यति। प्रक्रियायाः विषये किञ्चित् विस्तरेण अस्माभिः ज्ञेयं, पश्यामः। तत्र इमनिच् प्रत्यये परे प्रक्रियायाम् एकं विशिष्टं सूत्रं प्रवर्तते। षष्ठाध्यायस्य चतुर्थे पादे इदं सूत्रमस्ति, र ऋतो हलादेर्लघोः इत्यस्य सूत्रस्य विस्तरेण अध्ययनं युष्माकं पुस्तके कृतमस्ति। युष्माकं परीक्षार्थम् अध्ययनार्थं तद् अपेक्षते, परन्तु विस्तरेण अध्ययनम् अनन्तरं कुर्मः। इदानीं केवलं झटिति सूत्रस्य अर्थं वदामि। र ऋतो हलादेर्लघोः इति सूत्रेण इमनिच् प्रत्यये परे ऋकारस्य रेफः भवति। यत्र शब्दे ऋकारः अस्ति दृढ इत्यत्र यः ऋकारः अस्ति तस्य ऋकारस्य रेफः भवति। अतः द प्लस रु इत्यस्य स्थाने इदानीं द प्लस र इति भवति। दृढ इमन्, तत्र तेः लोपः भवति। टी सम्यकस्य लोपे कृते द्रढिमन् इति शब्दः सिद्ध्यति। अतः द्रढिमन् इति तत्र नकारान्त पुल्लिङ्गं प्रातिपदिकं। सो द्रढिमन् इति शब्दः नकारान्त पुल्लिङ्गं प्रातिपदिकं। तस्य प्रथमैकवचनं राजन् इत्यस्य राजा इति भवति, आत्मन् इत्यस्य आत्मा इति भवति, तथैव द्रढिमन् इत्यस्य द्रढिमा इति भवति। दृढस्य भावः सः द्रढिमा, नॉट सा द्रढिमा। अयम् आकारान्त स्त्रीलिङ्गः शब्दः नास्ति। अस्य द्रढिमा, द्रढिमानौ, द्रढिमानः अनेन प्रकारेण रूपाणि भवन्ति।
भवद्भिः एतादृशः इमनिच् प्रत्यान्तः बहवः शब्दाः श्रुतपूर्वाः एव स्युः। गरिमा, लघिमा, अणिमा, महिमा, एते बहवः प्रचलिताः शब्दाः। एते सर्वेपि नकारान्त मन् इत्यन्ताः शब्दाः सन्ति। सर्वेपि पुल्लिङ्गे प्रयुज्यन्ते। द्रढिमा इति तत्र तस्य प्रथमैकवचनस्य रूपं भवति। दृढस्य भावः द्रढिमा इति चतुर्थः शब्दः। चतुर्थः इत्युक्ते दृढत्वं, दृढता, दार्ढ्यम् एंड द्रढिमा, चत्वारः शब्दाः भावार्थे प्रयुज्यन्ते। अस्य इमनिच् प्रत्ययस्य विषये किञ्चित् अन्यदपि युष्माकं पुस्तके उक्तमस्ति। तत्र वर्णदृढादिभ्यः श्यञ्च इति सूत्रे दृढ इति शब्दः अस्ति। तत्र वर्ण इति शब्दः अपि अस्ति। अतः अनेन शब्देन किमुच्यते इति चेत् वर्णवाचि शब्देभ्यः अपि इमनिच् प्रत्ययः भवति। अतः श्वेत इत्यस्य श्वेतिमा, रक्तिमा, हरितिमा, पीतिमा, very well known words. This is actually the beauty of Tadhita Prakaranam. Lots of so familiar words are easily derivable using certain pratyayas. So raktima, shvetima, haritima, pítima एतादृशाः शब्दाः अत्र सिद्ध्यन्ति। पक्षे अन्ये प्रत्ययाः त्व, तल् इति सर्वे अपि भवन्ति एव। श्वैत्यं आदिवृद्धिं कृत्वा श्वैत्यं, श्वेतत्वं, श्वेतता इति रूपाणि अपि तत्र भवितुम् अर्हन्ति। अनेन प्रकारेण अस्माभिः आहत्य पञ्चशब्दाः दृष्टाः। दृढी इति प्रथमः शब्दः, दृढत्वं, दृढता, दार्ढ्यं तथा च द्रढिमा। इतोपि पञ्चशब्दाः द्रष्टव्याः। तत्र अग्रे अस्ति दृढतर, सरलः शब्दः। तरप् तम प्रत्ययौ सर्वैः ज्ञायते एव, कंपेरेटिव सुपरलेटिव। सो द्वयोः एकः, अनेकेषु एकः विशेषरूपेण वक्तव्यः इति चेत्। अतः एतौ द्वौ दृढौ, एतयोः अयम् अतिशयेन दृढः। सो बोथ ऑफ देम आर फर्म, बट दिस इज फर्मर इन दैट सेंस। अस्मिन् अर्थे दृढ शब्दात् द्विवचन विभज्योपपदे तरब ईयसुनौ, तत्र प्रत्ययद्वयम् उक्तमस्ति। तरब तथा ईयसुन्, ई दीर्घः अस्ति। तरब ईयसुन् इत्यनेन सूत्रेण तरप् प्रत्ययः, ईयसुन् प्रत्ययः। तरप् प्रत्ययस्य विषये तु किमपि नास्ति। दृढ प्लस तर बिकम्स दृढतर। ईयसुन् प्रत्ययस्य विषये अपि र ऋतो हलादेर् लघोः इति सूत्रं प्रवर्तते। अतः तत्र दृढ इत्यस्य दृढ इति भवति। सो दैट सूत्र हैज नथिंग कॉम्प्लेक्स, केवलं ऋकारस्य रेफः भवति। दृढ इत्यस्य दृढ इति भवति। दृढ प्लस ईयस्, ईयसुन् इत्यत्र नकारस्य इत्संज्ञा लोपः, उकारस्य इत्संज्ञा लोपः, ईयस् इति भवति। द्रढीयस् इति तत्र शब्दः सिद्ध्यति। प्रथमैकवचनं द्रढीयान्, श्रेयस् श्रेयान्, द्रढीयस् द्रढीयान् इति अत्र शब्दः सिद्ध्यति। एतत् स्मर्तव्यं, दृढीयान् इति न वक्तव्यं। र ऋतो हलादेर् लघोः इति सूत्रं स्मरणे स्थापनीयं। तत्र ऋकारस्य रेफः भवति। दृढीयान् इति न इति अनुचितं, द्रढीयान् इति वक्तव्यं। द्रढीयस् इति तत्र प्रातिपदिकम्। अनेन प्रकारेण द्वयोः यत्र तुलना क्रियते, कंपैरिजन, एतौ द्वौ दृढौ, एतयोः अयम् अतिशयेन दृढः इत्यत्र दृढतर तथा द्रढीयान्। द्रढीयान् इत्यत्र विद्यमानः इयसुन् प्रत्ययः अपि सर्वपरिचितः एव। गरीयान्, अणीयान्, महीयान्, लघीयान्, वरीयान्, बहवः प्रचलिताः शब्दाः तत्र सन्ति। अतः अत्र द्रढीयान् इति इमनिच् प्रत्ययान्त शब्दः, दृढतर इति तरप् प्रत्ययान्त शब्दः। अनेन प्रकारेण एतौ द्वौ शब्दौ द्वयोः तुलनायाम् अयम् अतिशयेन दृढः इत्यस्मिन् अर्थे प्रयुज्यते। The counterpart of that for many, so दृढतम and द्रढिष्ठ, एते सर्वे दृढाः, एतेषु अयम् अतिशयेन दृढः, सुपरलेटिव। अस्मिन् अर्थे दृढ इति शब्दात् अतिशायने तमबिष्ठनौ, पूर्वं किम् आसीत्? द्विवचन विभज्योपपदे तरब ईयसुनौ, टु प्रत्ययस्। इदानीमपि तमप् इष्ठन्, टु प्रत्ययस्। अतिशयने तमबिष्ठनौ इत्यनेन तमप् प्रत्ययः, इष्ठन् प्रत्ययः इति द्वौ भवतः। तमप्, द प्रक्रिया इज वेरी इजी, दृढ प्लस तम, दृढतम। इष्ठन्,
अगेन र ऋतो हलादेर लघोः इत्यनेन ऋकारस्य रेफादेशः दृढ प्लस इष्ठन् नकारस्य इत्संज्ञा लोपः दृढ प्लस इष्ट द्रु इत्यस्य द्र इति भवति द्रढिष्ठ इति रूपं सिद्ध्यति। अत्र सर्वत्र इन द लास्ट स्टेप देयर इज अ टिलोप टेः इति सूत्रमस्ति टिलोपं कृत्वा तत्र रूपं सिद्ध्यति द्रढिष्ठ द्रढीयस् इत्यत्र सर्वत्र अनेन प्रकारेण अत्र द्रढिष्ठ इति that last line copy paste it should be removed अस्य प्रथमैकवचनं दढिष्ठः इत्येव बालशब्दवत् भवति so I'll get rid of this line so द्रढिष्ठः अत्रापि दृढिष्ठः इति शब्दः असाधु अत्रापि रऋतो हलादेर्लघोः इत्यनेन रेफादेश नित्यं भवति अत्र विद्यमानः इष्ठन् प्रत्ययः अपि सुपरिचितः वरिष्ठ श्रेष्ठ कनिष्ठ गर्विष्ठ एते सर्वे अपि इष्ठन् प्रत्ययान्त शब्दाः अनेनैव प्रकारेण द्रढिष्ठ सो लेट्स टेक द स्टॉक ऑफ थिंग्स किं किं दृष्टम् एकः च्वी प्रत्ययः तदर्थम् एकः च्वी प्रत्ययः तत्र सिद्धः दृढी इति शब्दः तत्र तदनन्तरं चत्वारः भाववाचक प्रत्ययः त्व तल शय इमनिच् तदनन्तरं चत्वारः कंपैरिजन इत्यर्थे प्रत्ययाः तुलनार्थे प्रत्ययाः तरप तमप is one group iesun ishtan is another group 9 of them the last one अन्ते विद्यमानः दशमः शब्दः अत्र वस्तुतः तद्धित प्रत्ययः नास्ति परन्तु तद्धित प्रकरण सदृशी प्रक्रिया भवति अतः अत्र अयं प्रत्ययः दत्तः अस्ति दृढ इति शब्दात् श्रूयताम् दृढ इति शब्दात् दृढं करोति makes something firm or fixed दृढं करोति अस्मिन् अर्थे दृढ इति शब्दात् तत्करोति तदाचष्टे इति गणसूत्रेण धातुपाठे इदं गणसूत्रं विद्यते अनेन गणसूत्रेण णिच् इति प्रत्ययः विधीयते णिच् is the सनादि प्रत्यय mostly it is applicable to the verbs dhatus it is also applicable to pratipadhikas in a very specific meaning tat karoti tadachashte tat karoti इत्यस्मिन् अर्थे णिच् इति प्रत्ययः विधीयते तत्र तद्धित प्रकरणे अस्य अध्ययनं किमर्थम् इति चेत् णिच् प्रत्यये परे इष्ठन् प्रत्यय सदृशी प्रक्रिया भवति तत्र एकं वार्तिकम् अस्ति णौ इष्ठवत् प्रातिपदिकस्य कार्यं भवति इति वक्तव्यं सरलं वार्तिकं णौ इत्युक्ते णिच् प्रत्यये परे इष्ठवत् इष्ठन् प्रत्यय सदृशं प्रातिपदिकस्य कार्यं भवति इति वक्तव्यम् इति वार्तिकेन नो चेत् प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च this is more commonly known to students who have studied सिद्धान्त कौमुदी प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च इति गणसूत्रेण इष्ठन् प्रत्यय सदृशी एव प्रक्रिया भवति इष्ठवद् भावः भवति इति वदामः अतः दृढ प्लस णिच् इति स्थिते णिच् प्रत्यय सदृशी प्रक्रिया न भवति उपधा दीर्घ और उपधा गुण or whatever लोप none of those things happen इष्ठन् प्रत्यय सदृशी प्रक्रिया भवति अतः रऋतो हलादेर् लघोः इति सूत्रेण ऋकारस्य रेफः तदनन्तरं टिलोपः अतः दृढ प्लस णिच् दृढ प्लस ई तत्र दृढ प्लस ई दृढी इति सनाद्यन्त धातुः सिद्ध्यति सनाद्यन्ता धातवः इति धातुसंज्ञा अग्रे लटि लट् लकारस्य रूपाणि कुर्मश्चेत् दृढयति दृढयतः दृढयन्ति इत्युक्ते दृढं करोति दृढं कुरुतः दृढं कुर्वन्ति इति रूपाणि सो दृढयति दृढयतः दृढयन्ति इति रूपाणि भवन्ति अत्रापि रऋतो हलादेर् लघोः इत्यस्य प्रवृत्तिः अस्ति अतः दृढयति इति असाधु रेफादेशः अत्र नित्यं भवति अतः किं किम् अस्माभिः दृष्टं सी सिंगल स्लाइड वी सॉ 10 डिफरेंट तद्धित प्रत्ययस् भावे प्रत्ययः चत्वारः प्रत्ययाः दृष्टाः त्व तल शय इमनिच् अतिशयने अपि चत्वारः प्रत्ययाः तरप इयसुन् तमप इष्ठन् अव्ययरूपेण अभूत तद्भावे एकः प्रत्ययः च्वी तथा च धातुरूपेण तत्र इष्ठवद् भावः भवति तत्र एकः प्रत्ययः दृष्टः णिच्
अनेन प्रकारेण दृढशब्दस्य विषये अत्र अस्मिन् लेखे 10 प्रत्ययाः पाठिताः सन्ति। इतोपि बहवः प्रत्ययाः भवन्ति, परन्तु अत्र दशानाम् एव प्रत्ययानाम् अध्ययनम् अलम्। तत्र मया पूर्वमुक्तं रऋतो हलादेर्लघोः इति सूत्रं किञ्चित् अध्ययनार्थमस्ति। तस्मिन् विषये इदानीं पश्यामः। अस्मिन्नेव पाठे अयं विषयः अग्रे स्पष्टीक्रियते। रऋतो हलादेर्लघोः इत्यस्य सूत्रस्य कः अर्थः? सरलमेव सूत्रमस्ति। र इति आदेशः भवति, ऋतः ऋकारस्य र इति आदेशः भवति। कीदृशस्य शब्दस्य ऋकारस्य? हलादि शब्दः। शब्दस्य आदौ व्यञ्जनं भवेत्, हलादि शब्दः। तथा च तस्मिन् शब्दे विद्यमानः ऋकारः लघुसंज्ञकः स्यात्। एतादृशस्य ऋकारस्य र इति आदेशः भवति। कुत्र कुत्र भवति? इष्ठन् प्रत्यये परे भवति, इमनिच् प्रत्यये परे भवति, इयसुन् प्रत्यये परे भवति, तथा च णिच् प्रत्यये परे इष्ठवत् भावे कृते अपि भवति। अतः यः शब्दः हलादि अस्ति, यस्मिन् विद्यमानः ऋकारः लघुसंज्ञकः अस्ति, तादृशस्य शब्दस्य ऋकारस्य इष्ठन्, इमनिच्, इयसुन् इत्येतेषु त्रिषु प्रत्ययेषु परेषु किञ्च णिच् प्रत्यये परे अपि इष्ठवत् भावेन रेफादेशः अवश्यमेव प्रवर्तते। दृढ इति उदाहरणं। हलादि शब्दः अस्ति, तत्र विद्यमानः ऋकारः लघुसंज्ञकः अस्ति, अतः अत्र ऋकारस्य रेफादेशे कृते द्रढिष्ट, द्रढिमा, द्रढियां, द्रढयति इति सर्वाणि रूपाणि सिद्ध्यन्ति। ऋजु इति शब्दः ऋकारादिः अस्ति, हलादिः नास्ति, अतः अत्र इदं सूत्रं न प्रवर्तते। कृष्ण इति शब्दः हलादिः अस्ति, परन्तु तत्र लघु ऋकारः न विद्यते। ह्रस्व ऋकारः अस्ति, परन्तु संयोगे गुरु इत्यनेन तस्य गुरुसंज्ञा भवति, अतः अत्र लघुसंज्ञकः ऋकारः नास्ति, अतः अस्य विषये अपि रेफादेशः न भवति। सो ऋजु प्लस इष्ठन् रु इत्यस्य र इति न भवति, कृष्ण प्लस इमनिच् रु इत्यस्य र इति न भवति इति अत्र अस्य सूत्रस्य आशयः। तर्हि now this is very interesting, तर्हि दृढ इत्येतादृशाः के शब्दाः अस्य सूत्रस्य प्रयोगं दर्शयन्ति? कस्मिन् शब्दे रऋतो हलादेर्लघोः इति सूत्रस्य प्रयोगः दृश्यते? कस्मिन् शब्दे इदं सूत्रं प्रयुज्यते इति पृच्छामश्चेत् तत्र वस्तुतः वार्तिककारेण एतादृशानां शब्दानां परिगणनमेव कृतमस्ति। सो तत्र तस्मिन्नेव सूत्रे एकं वार्तिकं विद्यते, तस्मिन् वार्तिके सर्वेषां शब्दानाम् आवली एव दत्ता अस्ति। पृथु, मृदु, भृश, कृश, दृढ तथा च परिवृढ, एते 6 शब्दाः अत्र निर्दिष्टाः सन्ति। एतेषां विषये एव इदं सूत्रं प्रवर्तते। तत्र सूत्रे तु जनरल क्राइटेरिया हलादिः भवेत् शब्दः, तत्र ह्रस्वः ऋकारः भवेत्, लघु ऋकारः भवेत् इति सर्वम् उक्तमासीत्, परन्तु वार्तिककारेण तदनन्तरं किं स्पष्टीकृतं? केवलं 6 शब्दाः एव सन्ति। पृथु, मृदु, भृश, कृश, दृढ, परिवृढानामेव रत्वम् इति वार्तिकं तेन तत्र स्थापितं। काशिकायामपि अस्मिन् विषये उक्तं परिगणनम् अत्र कर्तव्यं। पृथुं, मृदुं, भृशं चैव, कृशं च, दृढमेव च, परिपूर्वं वृढं चैव षडेतान् रविधौ स्मरेत्। अतः एतान् शब्दान् विहाय अन्येषां विषये कृत इति शब्दः अस्ति, सः अपि हलादिः अस्ति, तत्रापि लघुऋकारः विद्यते। मातृ इति शब्दः अस्ति, तत्रापि लघुऋकारः हलादिः। एतेषां शब्दानां विषये इदं सूत्रं न प्रवर्तते। अतः कृत इति शब्दस्य णिच् प्रत्यये कृते इष्ठवद्भावे कृते अपि तत्र इष्ठवद्भावः तु अवश्यं भवति, परन्तु तत्र रऋतो हलादेर्लघोः इति सूत्रं न प्रवर्तते। अतः कृतयति इत्येव भवति, मातयति इत्येव भवति, भ्रातयति इत्येव भवति। एतेषां षण्णाम् एव शब्दानां विषये अत्र रत्वं भवति इति आशयः। अनेन प्रकारेण अस्मिन् पाठे
दृढशब्दात् विद्यमानाः दशतद्धितप्रत्ययाः तेषाम् उदाहरणानि तथा च अन्ते रऋतो हलादेर्लघोः इति सूत्रस्य विस्तरेण विवरणं तत्र विद्यमानं वार्तिकं तस्य अर्थः इदं सर्वं पाठितमस्ति। अत्र भवतां पुस्तके विद्यमानस्य 87-तमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 99-तमः पाठः मतुप् इति प्रत्ययस्य विषये किञ्चित् विवृणोति। पुनरेकवारं सरलः विषयः प्रायेण सर्वैः ज्ञायते। तद् अस्य अस्ति अस्मिन् इति मतुप् इति सूत्रम्। अनेन सूत्रेण तद् अस्य अस्ति that belongs to someone, तद् अस्मिन् अस्ति that is inside something इत्येतयोः अर्थयोः मतुप् इति तद्धितसंज्ञकः प्रत्ययः भवति। शक्तिः अस्य अस्ति शक्तिमत् इति प्रातिपदिकं, शक्तिमान् नो चेत् शक्तिमती इति तत्र रूपं भवति। शक्तिः अस्य अस्ति सः शक्तिमान् पुरुषः। कुत्रचित् मतुप् इति प्रत्यये कृते मकारस्य वकारादेशः अपि भवति। तस्मिन् विषये विस्तरेण अग्रिमपत्रे पश्यामः, परन्तु इदानीं केवलं परिचयः। मकारस्य कुत्रचित् वकारादेशः भवति। सो लक्ष्मीवान् इति वदामः, लक्ष्मीमान् इति नास्ति। तत्र वस्तुतः मतुप् प्रत्ययः एव, परन्तु तत्र लक्ष्मीः अस्य अस्ति, अत्र लक्ष्मीवान् इति मकारस्य वकारादेशः भवति। स्त्रीत्वे विवक्षिते मतुप् प्रत्ययान्तशब्दात् नीप् इति प्रत्ययः विधीयते। शक्तिमती लक्ष्मीवती इति रूपाणि सिद्ध्यन्ति। इदानीम् अस्य मतुप् प्रत्ययस्य विषये वार्तिककारेण किञ्चित् विशिष्टम् उक्तमस्ति। वार्तिककारः वदति यद्यपि अयं मतुप् प्रत्ययः सूत्रेण सामान्य अर्थे उक्तः, तथापि प्रामुख्येन मोस्ट्ली अयं मतुप् प्रत्ययः विशिष्टेषु षट्सु सन्दर्भेषु एव विधीयते। इत्युक्ते तद् अस्य अस्ति इति सामान्यः अर्थः यत्र अस्ति, तत्र कश्चन अन्यः अर्थः अपि तस्मिन् सन्दर्भे भवेत्। कः तादृशः अर्थः इति चेत् षट् अर्थाः तेन परिगणिताः। भूम निन्दा प्रशंसासु नित्ययोगे अतिशायने संसर्गे अस्ति विवक्षायां भवन्ति मतुपादयः। षट् अर्थाः के भूमा निंदा प्रशंसा नित्ययोग। Remember samasa prakaranam, we talked about nitya, the word in the context of niraparadhi. So tatra आदौ कर्मधारय समासः अस्ति, तस्य तस्मादुपरि अस्माभिः मतु प्रत्ययः कृतः। तत्र अस्माभिः कः निर्णयः कृतः इति चेत् अधिकः अर्थः कश्चन अस्ति। Maybe nitya is one example that we gave at that time. नित्यं निरपराधः अस्य अस्ति, अधिकः अर्थः अस्ति चेत् तत्र वृत्तिद्वयं भवितुम् अर्हति, परन्तु एकः एव अर्थः अस्ति चेत् वृत्तिद्वयं न कर्तव्यम् इति अस्माभिः तत्र निर्णयः कृतः. So that will now fall in place after studying this. So मतु प्रत्ययः षट्सु अर्थेषु विधीयते. नित्ययोगः इति अस्ति, अतिशयनं, संसर्गः. So एते सर्वे अर्थाः तत्र विग्रहवाक्ये न भवन्ति. सो गन्धः अस्य अस्ति, रूपम् अस्य अस्ति, लक्ष्मी अस्य अस्ति, शक्तिः अस्य अस्ति, अनेनैव प्रकारेण विग्रहवाक्यं लिख्यते, परन्तु तत्र कश्चन अन्यः अर्थः अपि तत्र अपेक्ष्यते, अपेक्षितः अस्ति। यथा लक्ष्मीः अस्य अस्ति इत्यत्र विपुलं, लक्ष्मीवान् means what? If you only have 100 rupees, nobody will call you लक्ष्मीवान्. So लक्ष्मीः अस्य अस्ति इत्युक्ते विपुलं. सो कश्चन एकः अर्थः तत्र अवश्यं विद्यते। शक्तिः अस्य अस्ति इत्युक्ते संसर्गः, नो चेत् विपुलं, नो चेत् प्रशंसा. सो रूपम् अस्य अस्ति इत्यत्र प्रशंसा भवति। नित्यम् इत्यस्मिन् अर्थे गन्धः अस्य अस्ति, नो चेत् अस्याः अस्ति, दिस् शुड् बि अस्य, गन्धः अस्य अस्ति,
So we remember the gandha, saw this example. Gandha is inseparable from the object. Tatra tasya पृथक्करणं न शक्यम् अतः नित्ययोगः. अतिशयनम् इदानीम् अस्माभिः दृष्टं superlative or comparative संसर्ग एतानि सर्वाणि उदाहरणानि भवतां पुस्तके न सन्ति अतः एतेषाम् अध्ययनं प्रायेण तादृशं नावश्यकं केवलं मया अत्र परिगणनं कृतमस्ति. तत्र पुस्तके किमस्ति इति चेत् मतु प्रत्ययस्य मकारस्य कुत्र कुत्र वकारादेशः भवति. यथा लक्ष्मीवान् इति वकारादेशीकृते रूपं सिद्ध्यति तत्र मतुप् प्रत्ययस्य मकारस्य वकारादेशः कुत्र कुत्र भवति इति चेत् 4 or 3 important rules and 1 exception. So 4 important rules need to be memorized. येषाम् अन्तिमः वर्णः अकारः अस्ति, आकारः अस्ति, मकारः अस्ति, नो चेत् वर्ग प्रथम, वर्ग द्वितीय, वर्ग तृतीय, वर्ग चतुर्थः एतेषु कश्चन अस्ति. एग्जाम्पल रूप इत्यत्र अकारः अन्ते अस्ति अतः रूपवान् इति वदामः. विद्या आकारः अन्ते अस्ति विद्यावान् इति वदामः. किं मकारः अन्ते अस्ति किंवान् इति वदामः. वर्ग प्रथमस्य उदाहरणं दत्तमस्ति विद्युत् तत्र तकारः अस्ति विद्युत्वान् इति वदामः. अत्र जष्ट्वं न भवति सः भिन्नः विषयः. एतानि सर्वाणि अत्र प्रथमस्य नियमस्य उदाहरणानि. येषाम् उपधावर्णः सेकेंड लास्ट पेनल्टिमेट येषाम् उपधावर्णः अ अस्ति नो चेत् आ अस्ति नो चेत् म अस्ति. किम् उदाहरणं यशस् इत्यत्र अन्ते सकारः अस्ति सो फर्स्ट रूल इज नॉट एप्लीकेबल परंतु उपधायाम् अकारः अस्ति सो यशस्वान्. भास तत्र अन्ते सकारः अस्ति परंतु उपधायाम् आकारः अस्ति भास्वान्. लक्ष्मी अन्ते ईकारः अस्ति सो फर्स्ट रूल इज नॉट एप्लीकेबल परंतु तस्य उपधायां मकारः अस्ति म प्लस ई सो लक्ष्मीवान्. So these two are the most important rules. अंतिम वर्णः अ आ म, उपधा वर्णः अ आ म, नो चेत् अंतिम वर्णः वर्ग द्वितीयः, वर्ग प्रथमः, वर्ग द्वितीयः, वर्ग तृतीयः, वर्ग चतुर्थः. तत्र विशिष्टानां संज्ञा शब्दानां विषये अपि वकारस्य मकारादेशः भवति. कानिचन उदाहरणानि पूर्वस्मिन् वर्गे अपि दृष्टानि. अमरावती, शरावती, ऋषीवती, मुनीवती इत्यत्र सर्वत्र मकारस्य वकारादेशः भवति. एकः तत्र अपवादः नो चेत् निषेधः अस्ति. यवादिगणः इति कश्चन गणः विद्यते. तत्र गणपाठे पश्यामश्चेत् यवादिः इति कश्चन गणः अस्ति. लिस्ट ऑफ वर्ड्स तत्र यवादिगणः अस्ति. अस्मिन् गणे ये शब्दाः विद्यन्ते तेषां विषये अयं वकारादेशः न भवति. मादपधायाश्च मतोर्वो अयवादिभ्यः इति सूत्रम्. सो यव इति शब्दः अस्ति वस्तुतः अन्ते अकारः अस्ति तस्य यवमान् इति रूपं भवति. भूमि अस्ति भूमि इति शब्दः अत्र यवादिगणे निर्दिश्यते अतः भूमिमान् इति भवति. अनेनैव प्रकारेण यवादिगणस्य विषये अयं निषेधः प्रवर्तते. तद्विहाय अन्ये त्रयः नियमाः ये दत्ताः सन्ति तैः मकारस्य वकारादेशः भवति. मतुप् इत्यस्य वतुप् इति परिवर्तनं भवति. अन्यत्र कुत्रापि न भवति. एतत् सर्वम् उक्त्वा तत्र भवतां पुस्तके एकस्य शब्दस्य विषये विशिष्टरूपेण उक्तमस्ति अतः तदपि मया अत्र दीयते. चन्द्रः इति शब्दः अस्ति अन्ते अकारः अस्ति अतः अवश्यं तत्र मकारस्य वकारादेशः भवेत्. अतः चन्द्रः अस्य नो चेत् अस्याः अस्ति अत्र चन्द्रवती इति रूपं भवेत्. मकारस्य वकारादेशः भवेत्. चन्द्रमती इति रूपम् अत्र न भवेत् इति आशयः. अत्रैव भवतां पुस्तके विद्यमानः 99-तमः पाठः समाप्तः. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 15-तमः पाठः चरित्र, चारित्र, चारित्र्य इत्येतेषां शब्दानां साधुत्वं प्रतिपादयति. तत्र चरित्र इति प्रथमः शब्दः व्यवहारः, शीलम्, आचरणं, स्वभावः इत्यस्मिन् अर्थे प्रयुज्यते.
तत्र भवतां पुस्तके कानिचन उदाहरणानि अपि दत्तानि सन्ति। मया निगाद्यं जगपतीनां गोत्रं चरित्रं च विचित्रमेषाम् and so on. You can go through this, nothing to explain. एतेषाम् अर्थः नापेक्षते, केवलम् एतानि उदाहरणानि सन्ति। अत्र विद्यमानस्य चरित्र इति शब्दस्य कः अर्थः इति चेत् व्यवहारः, आचरणं, शीलम् इति अर्थः इत्येव ज्ञेयम्। तत्र विद्यमानः द्वितीयः शब्दः चारित्र इति। तत्र चरित्र इति शब्दात् अण इति तद्धितप्रत्ययः स्वार्थे विधीयते। इत्युक्ते अण प्रत्ययः विधीयते परन्तु अर्थे परिवर्तनं न भवति। अतः चरित्र इति शब्दात् अण प्रत्यये कृते चारित्र इति शब्दः, नो चेत् चर गतौ इति धातोः इत्रन् इति उणादि प्रत्यये कृते अपि अत्र अस्य व्युत्पत्तिः दीयते। सो भिन्नैः प्रकारैः व्युत्पत्तिः सम्भवति। चरित्र शब्दात् अण इति तद्धितसंज्ञक प्रत्ययेन चारित्र इति शब्दः सिद्ध्यति, नो चेत् चर गतौ इति शब्दात् इत्रन् प्रत्यये कृते अपि चारित्र इति शब्दः सिद्ध्यति। एतादृशम् एकस्यैव शब्दस्य भिन्नाः व्युत्पत्तयः कुत्रचित् भवितुमर्हन्ति। वैयाकरणानां मतान्तराणि. So somebody prefers tadhita vritti, somebody prefers krudanta form, somebody prefers unadyanta form, and so on. भिन्नेषु प्रदेशेषु वर्तमानानाम् उदात्त अनुदात्तादि भेदानां कारणेन अपि एतादृशः व्युत्पत्तिभेदः सम्भवति. So when you apply swarthe ana, there is a slight difference in the swara, udatta anudatta. When you apply itran, there is going to be a slight difference in the swara. So some regions, when they pronounce it in a certain way, the chara plus itran derivation makes sense. Some other regions, charitra plus ana derivation makes sense. So अत्र स्वरविधानं तत्र विद्यमानं भेदं दृष्ट्वा नो चेत् वैयाकरणानां मतान्तराणि इति कारणम् अतः भिन्नाः व्युत्पत्तयः भवितुम् अर्हन्ति। तत्र चारित्रं शब्दस्य अपि कानिचन उदाहरणानि सन्ति। चारित्रेण च को युक्तः सर्वभूतेषु को हितः, चारित्रं येन मे लोके दूषितं दूषितात्मना इति उदाहरणानि सन्ति। तृतीयः शब्दः चारित्र्यम् इति समानार्थकः एव। चरित्र मीन्स चारित्र्य। सो तत्र चरित्र इति शब्दात् स्वार्थे श्यञ् इति प्रत्ययः क्रियते। सद्व्यवहारः, नो चेत् उत्तमः स्वभावः, शीलम् इत्येतेव सर्वे अर्थाः। चारित्र्येण विहीनः आढ्योऽपि च दुर्गतः भवति इति मृच्छकटिके विद्यमानम् उदाहरणम्। इति त्रयः शब्दाः समानार्थकाः सन्ति इति अस्मिन् लेखे उक्त्वा अन्ते कश्चन चतुर्थः शब्दः उक्तः अस्ति, चरितम् इति शब्दः। So understand this. चरित्र, चारित्र, चारित्र्य एतेषां त्रयाणां तु अर्थः समानः एव। चरितम् इति चतुर्थः शब्दः, अयं शब्दः द्वयोः अर्थयोः प्रयुज्यते। चरितम् इति शब्दः चरित्र इत्यस्मिन् अर्थे अपि प्रयुज्यते, नो चेत् स्वभावः। सो चरित्र इत्युक्ते किं? शीलम् इति अर्थः, उत्तमः स्वभावः इति अर्थः। परन्तु चरितम् इति शब्दः आचरणं, स्वभावः इति अर्थे अपि प्रयुज्यते। सो तत्र चरित्रार्थे चरितं रघुनाथस्य शतकोटिप्रविस्तरं, नो चेत् शाकुन्तले अपि चरितं लिखन्ति इति प्रयोगः अस्ति। स्वभावार्थे चरित इति शब्दः उदारचरितानां तु वसुधैव कुटुम्बकम् इति प्रसिद्धं सुभाषितम्। उदारचरितम् इत्युक्ते उदारम् आचरणम् अस्ति, उदारः स्वभावः अस्ति इति अर्थः। अनेन प्रकारेण चरितम् इति शब्दस्य द्वौ अर्थौ, अन्ये त्रयः शब्दाः तु एकस्मिन् एव अर्थे शीलं, स्वभावः, उत्तमः स्वभावः इत्यस्मिन् अर्थे एव प्रयुज्यन्ते। अनेन प्रकारेण अस्मिन् लेखे चरित्र, चारित्र, चारित्र्य तथा च चरितम् इत्येतेषां चतुर्णां शब्दानाम् उदाहरणानि तथा च तेषां व्युत्पत्तिः, कः प्रत्ययः इति दत्तमस्ति। अत्रैव भवतां पुस्तके विद्यमानस्य 15,100तमस्य पाठस्य अध्ययनं समाप्तम्। तत्र एकः प्रश्नः अस्ति, दृढयति इत्यस्य क्त प्रत्ययान्तरूपं किं भवति? सो इट इज मोस्टली हाइपोथेटिकल, परन्तु दृढि इति धातुः, अतः दृढित इति तत्र क्त प्रत्ययान्तरूपं भवति। I don't know if anybody has actually used those kind of forms, because more and more complex dhatus you make, it more and more becomes hypothetical.
अत्र कश्चन प्रश्नः अस्ति, गीतायां ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते, नो चेत् समिद्धो अग्निः भस्मसात् कुरुते अर्जुन इति प्रयोगः, अत्रापि भस्मसात् इति सम्पूर्णरूपेण भस्मी भवति इति एव अर्थः। तत्र अभूत तद्भावस्य सम्पूर्णरूपेण आरोपणं भवति। सो एंटायर सेट ऑफ कर्मास इज कंप्लीटली कैंसल्ड आउट इति आशयः। अतः तत्र साति प्रत्ययः कस्मिन् अर्थे प्रयुज्यते इति चेत् कार्त्स्न्यार्थे प्रयुज्यते।